देवधाम द्वारा काशी में ब्राह्मण भोज एवं गौ सेवा। काशी को मोक्ष की नगरी कहा जाता है। यहाँ की गई कोई भी सेवा, चाहे वह ब्राह्मण भोज हो या गौ सेवा, किसी भी अन्य स्थान से कई गुना अधिक पुण्य देती है। यहाँ की भूमि स्वयं विश्वनाथ जी के चरणों से पवित्र है। ब्राह्मण भोज से पितरों की शुद्धि होती है तथा पितरों के पाप दूर होते हैं। अच्छे कर्मों से लक्ष्मी जी प्रसन्न होती हैं तथा जीवन में आर्थिक समृद्धि आती है। कृष्ण ने कहा है, गायों की सेवा करने से सभी देवता प्रसन्न होते हैं। गौ सेवा से साधु संतों की प्राप्ति, सुख शांति की प्राप्ति होती है तथा सुखी जीवन का मार्ग दिखता है। ओम मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनो हरि। आए देवधाम पितृपक्ष में आप लोगों के कल्याण और आपके पितरों के परम उद्धार के लिए आज गौ सेवा का विधान रखा है। गौ माता ही एक ऐसी हैं जिनके प्रत्येक रोम में प्रत्येक देवता का वास है, इनके रोम रोम में देवता का वास है। और एक गौ सेवा कर देने से सभी देवताओं के पूजन का महत्व फल प्राप्त हो जाता है। यह इतना महत्व है, इतना कल्याणकारी है। देवधाम आप लोगों के परम कल्याण हेतु आज गौ सेवा का विधान रखा है। आज इस गौशाला में आप लोगों का स्वागत है कि आप लोगों के नाम गोत्र से आज गौ सेवा होने जा रहा है। ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिर्जयत्राः स्थिरैरङ्गैः तुष्टवा गोशस्तनूभिर्व्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा यत्रा न चक्रा जरसं तनूनां पुत्राशो यत्र पितरो भवन्ति मानो मध्यारीरिखताजुर्गन्तो अदितिर्दौरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनितवां द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्ति विश्वे देवाः शांति ब्रह्म शांति सर्वगुण शांति शांतिरेव शांति श्यामा शांतिरेधि यतो यतः शमीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशांतिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीपुरंदराभ्यां नमः। माता पितृचरणकमलेभ्यो नमः। इष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्राम देवताभ्यो नमः। स्थान देवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। विश्वेशं माधवं दुण्डिं दण्डपाणिं च भैरवं वन्दे काशीं गुहां गङ्गां भवानी मणिकर्णिकां वक्रतुण्डमहाकायो सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्मविष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। मंगलमूर्तये नमः। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुः आज्ञा प्रवर्तमानस्य अद्य श्रीब्रह्मणो अहनि द्वितीये प्रहरार्धे भूर्लोके जम्बूद्वीपे भारतवर्षे भरतखंडे आर्यावर्तिक देशांतर्गत अभिमुक्त वाराणसी क्षेत्रे आनंदवने महाश्मशाने गौरी मुखे त्रिकंटक विराजते भगवती भागीरथ्याः उत्तरवाहिन्याः पश्चिम दिग्भागे परहोआदि षष्ठी संवत्सराणां मध्ये कालयुक्त नामाब्द संवत्सरे श्री सूर्य दक्षिणायने वर्षा ऋतौ महामांगल्य प्रथमाशानां मासोत्तमे मासे पुण्य पवित्र मासे आश्विन मासे शुभे कृष्णपक्षे द्वादश्यां शुभ पुण्यतीथौ वासरस्तु वासरान्वितायां मार्कण्डे गोत्रः सिद्धनाथी वाराह श्रीनिवास कौशिकाशा गोत्रः नीतिका रीतिका क्षत्रिय गोत्रः धवल राजपूत कश्यप गोत्रः अभिषेक भगोतिया कश्यप गोत्रः मनोज नायर वाल्मीकि गोत्रः तुषार काले वाल्मीकि गोत्रः दिलन मस्ताकर पायडी पाल गोत्रः पटला साई नागालक्ष्मी भारद्वाज गोत्रः चेपूरी रामेश्वरी भारद्वाज गोत्रः सुनील नक्षत्र मेष राशि सत्यनारायणा ऋषि जियान दानी कश्यप गोत्रः ऋषि जियन दानी रेचरला गोत्रः रविंद्र बाबू कोगंती कश्यप गोत्रः अंशुमान कंकन विष्णु गोत्रः कुलाकड़ा जयकुमार विष्णु गोत्रः रघुपति व वशिष्ठ गोत्रः अनिल प्रभाकर कश्यप गोत्रः मंजरी चौधरी कौशल गोत्रः श्रीमती सुदेश कपूर भार्गव गोत्रः शरद देशपांडे दृष्टि देशपांडे वशिष्ठ गोत्रः सचिन सोमकुमार कश्यप गोत्रः ऋषि जियानदानी अमुक गोत्रः श्रीनिवास कुड़वा कश्यप गोत्रः सुरेश प्रसाद सिंह विश्वामित्र गोत्रः प्रीतम बैधुन कृष्णा वशिष्ठ गोत्रः चावी बोहरा डलाब गोत्रः कुलदीप कुमार भांबरी वत्स गोत्रः सिद्धेश देसाई शिवाधोतरा गोत्रः नटराजन एस विष्णु गोत्रः वेंकट प्रसाद बालकृष्णन सिंघल गोत्रः रेणु गुप्ता कश्यप गोत्रः योगेश जेंडे शिव गोत्रः साई रामनाथन कश्यप गोत्रः सुवीरधार अमु गोत्रः अनिता काठे मौदगल्य गोत्रः श्रीहर्ष सांडिल्याशा गोत्रः गौरी मेला सुधाकर बंसल गोत्रः मनोज कुमार झुंझुनवाला वशिष्ठ गोत्रः जोगेश्वरी बादामी अत्रि गोत्रः दक्षिण कश्यप गोत्रः शरद अर्चना गुप्ता शिवा गोत्रः उमा देवी कश्यप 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 गोत्रः योगेश शंकर नाइक कौचस्य गोत्रः सुमंत महापात्र कश्यप गोत्रः देवाशीष मिश्रा कश्यप गोत्रः अंशुल त्रिपाठी अमुक गोत्रः तुकाराम गहलोत गोत्रः कविता विश्वनोई कश्यप गोत्रः तान्याहोप शिवा गोत्रः टी पलानी कुमार अमुक गोत्रः अनिता काठे मांडव्य गोत्रः परीक्षित आब्बा शाहे महांकाल हरिवंशी गोत्रः कविता अत्रि गोत्रः महेंद्र यादव कौशयप गोत्रः कमल अरोरा कश्यप गोत्रः राधाजी सांडिल गोत्रः भास्कर भावल अनाथ कुला गोत्रः चामर्थी वीरा वेंकट सत्य रमेश अमो गोत्रः सगन भुजबल कश्यप गोत्रः देवाशीष मिश्रा अत्रि गोत्रः अंशुल कुमार भरतवाजा गोत्रः जी राधाकृष्णन कश्यप गोत्रः सुमन बूर गुहेन मंगल गोत्रः कोड्डाथी मैया वशिष्ठ गोत्रः सिद्धार्थ देसाई नदार गोत्रः ओस्विनडी वाधुलस गोत्रः शरद कुमार शिष्ट कश्यप गोत्रः तन्मय प्रमाणिक कौंडिन्य गोत्रः एस गुरुदत्त मित्तल गोत्रः पराग मित्तल कश्यप गोत्रः हितेश वज्रलाल राठौड़ शुक्राचार्य गोत्रः आकाश अमृतलाल आत्रेय गोत्रः चंद्रकांत रथ कश्यप गोत्रः सत्येंद्र राय कौंडिन्यासा गोत्रः अरुण प्रसाद शर्मा कलुवाला कश्यप गोत्रः रोहित दीपक मध्यान भारद्वाज गोत्रः अजित दिवाकर विश्वधरसा ऋषि गोत्रः नागराजू कंधुकुरी अत्रि गोत्रः जनक हरेंद्र सिंह अत्रि गोत्रः विश्वनाथ यादव पराशर गोत्रः श्री वैभव पाटिल कश्यप गोत्रः प्रवीण देव कृष्णन भाटिया कौंडिन्या गोत्रः पिल्ली वेंकट जगतूला सर्वैश्वर्या कश्यप गोत्रः अभिषेक जायसवाल अच्युतानंद गोत्रः। विश्वनाथ दास श्री वस्तु पुरुष महर्षि गोत्रः चेनुमल्ला शिवा कुमार संख्या वंश गोत्रः एकनाथ हीरामन निगमडी मुरकुला गोत्रः अनुषा सरबू सिंह गोत्रः सिद्धार्थ शंकर लागुरी भारद्वाज गोत्रः संग्राम केसरी राउतराय शिवा गोत्रः पुट्टारामा शिवा गोत्रः कार्तिकेयन एल कश्यप गोत्रः राजेश गजानन लेले जम्बू महर्षि गोत्रः नरसिंहन कौंडिन्यस्य गोत्रः ठाठा वेंकट कल्याणराम कश्यप गोत्रः आदित्य राकेश माथुर रवि गोत्रः पद्मनाभय्या वेलूरु कश्यप गोत्रः नील डिसिल्वा पैदीपल्ला गोत्रः कृष्णमोहन दाई रेड्डी कश्यप गोत्रः कुलदीप कुमार तंदो कश्यप गोत्रः प्रसाद कुंजु पिल्लई भारद्वाज गोत्रः लालिमा पाठक जम्बू महर्षि गोत्रः उमेशा देव गौतम गोत्रः शैलेश भट्ट सिम्बू महर्षि गोत्रः धनशेखर सांडिल गोत्रः विश्वजित बनर्जी अत्रि गोत्रः विंध्याचल यादव अत्रि गोत्रः निखिल छतरोडिया गोठरीवाल गोत्रः सौरभ कश्यप गोत्रः हर्ष अक्कावार पराशर गोत्रः सुशील कुमार पांडे अत्रि गोत्रः नवलदीप पठानिया विष्णु गोत्रः रमेश शिवा गोत्रः जनकराज एस भारद्वाज गोत्रः are Ganesh Bhardwaj गोत्रः देवेश भारद्वाज मौदगल्य गोत्रः सुनील सांडिल गोत्रः पिनाकी दत्त शुक्राचार्य गोत्रः आशीष अमृतलाल कश्यप गोत्रः भोला पीड वर्धक ब्रह्मर्षि गोत्रः MSN Shastri Srivastava गोत्रः चेन्नोज्वला अनंत स्वामी कौशल गोत्रः रवि अरोरा कश्यप गोत्रः रंजन उत्तम शिरोडकर चक्रपाल गोत्रम कार्तिक कश्यप गोत्रः यासिका कत्याल श्रीवत्स गोत्रः स्मिथाजी कश्यप गोत्रः नामदेव कदम भारद्वाज गोत्रः अभिषेकधार शिव गोत्रः रवि वीरप्पन ओसवाल गोत्रः देव्यांश डी जैन अमु गोत्रः मीना छगन भुजपल कौंडिन्यस्य गोत्रः ठाठा वेंकट कल्याणराम अग्नि गोत्रः शालू शर्मा कौंडिन्य गोत्रः अरविंद पांडुरंग नाडकर्णी नायर गोत्रः रेणु मोहन कश्यप गोत्रः स्वदेश कुमार कश्यप गोत्रः भरत कांति भाई मिस्त्री भारद्वाज गोत्रः गौरव भाटिया कुंभ राशि सद्भिषा नक्षत्र पैडिपाला गोत्रः राजा शेखर रेणुका गोत्रः चंद्रशेखर मुरुगेश यावगल चामुंडा गोत्रः कुमांडराई शांताकुला गोत्रः थल्ला श्रीनिवास सोलाला गोत्रः मंडला सेना रेड्डी कश्यप गोत्रः रोहित दीपक मध्यान शिवा गोत्रः नटराजन भानुमति अमुक गोत्रः शमाला रवितेजा भारद्वाज गोत्रः शीशपाल कश्यप गोत्रः ऋषि जियांदानी कपिलस्य गोत्रः शंकर शर्मा भारद्वाज गोत्रः अनंत प्रसाद होला कश्यप गोत्रः ऋषि जियांदानी हरितसा गोत्रः श्रीनिवासन कश्यप गोत्रः सतीश बाबू गुंडूपल्ली वशिष्ठ गोत्रः प्रमोद कुलकर्णी पशुपुनेठी गोत्रः गौतम श्रीगिरी कौंडिन्य गोत्रम तलायुर कृष्णमूर्ति जयरामन कौंडिन्य गोत्रः श्रीकांत भंडारकर कौंडिन्य गोत्रः श्रीकांत भंडारकर कौंडिन्य गोत्रः विनय वासुदेव साटम कौरव गोत्रः जय हरेंद्र व्यास वाल्मीकि गोत्रः संतोष चंद्र कटराव मानकोष्कर पैदिपाला गोत्रः अब्बी रेड्डी सूर्यनारायण सत्यनारायण वरप्रसाद कश्यप गोत्रः प्रफुल्ल निम्बालकर पैडिपाला गोत्रः अक्की रेड्डी वरप्रसाद कश्यप गोत्रः विप्लव प्रशांत कश्यप गोत्रः विक्रम विठल कोचरेकर कश्यप गोत्रः। शुभी भटनागर नागस्य गोत्रः नीलादि विहारी राउट कश्यप गोत्रः प्रशांत are अमीन भारद्वाज गोत्रः रीमा महेंद्र जोशी कश्यप गोत्रः मृगेश अंबालाल पटेल सांडिल्य गोत्रः विनात चक्रवर्ती कौंडिन्यस्य गोत्रः ठाठा वेंकट कल्याण राम कपिल गोत्रः अरमान सिंह गोयल गोत्रः आशुतोष अरुण गुप्ता कश्यप गोत्रः सुभाष कुमार भारज वत्स गोत्रः प्रताप सिंह किशन सिंह ठाकुर कश्यप गोत्रः पारुल सक्सेना गौतम गोत्रः मनोहर नंजुदियाह अमो गोत्रः कुलभूषण पय्याडे भारद्वाज गोत्रः अवनीश असवाल विपर्ला गोत्रः विजय चंद्र अलापति गर गोत्रः संगीता देव गवांका विश्वाकम नक्षत्रम रणजीत राजेश शिवा गोत्रः जगदीश के एस पाला गोत्रः प्लासीराम वंसल गोत्रः डॉक्टर मखनलाल अग्रवाल कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः रमेश दत्त दीक्षित विपर्ला गोत्रः मूलपुरी वेंकट रंगा प्रसाद आत्रेयसा गोत्र पुरुषोत्तम राजू सारिकोंडा मघम नक्षत्रम शीला संजीव शिवा गोत्रः बालाजी पिल्लई गौतम गोत्रः अजय कुमार दुबे धनंजय गोत्रः चेतन सामंत गोविंदा गोत्र मंजुला जगदीश पुण्यश्री भारद्वाज गोत्रः राजेंद्र कुमार जोशी वशिष्ठ गोत्रः नरसिंह राव बदेरदिन्नी मुंगुदाइयांग गोथराम गोत्रः अरुण कुमार दुरईराजन कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः चारु त्यागी कैम गोत्रः गोपाल कैम खेमका गोत्रः श्रीनाथ खेमका कश्यप गोत्रः विजय बावने माणक भंडारी गोत्रः करुण नाइट राबा कश्यप गोत्रः गणपति शंकरण अग्नि गोत्रः शालू शर्मा कश्यप गोत्रः रश्मि उमाशंकर तिवारी कौशिक गोत्रः शेखर तलवलकर कश्यप गोत्रः शैलजा हेगड़े कौशिक गोत्रः रंजन पटनायक कश्यप गोत्रः गोपाल भूटानी मट्यारी और नुख तन्ना गोत्रः विजय नरवानी पांडुऋषि गोत्रः संतोष गंगोने अत्रि गोत्रः अमित राणा सेनोला गोत्रम सूर्यप्रकाश चेरुकुपल्ली कश्यप गोत्रः गोपीनाथ एच कश्यप गोत्रः राजेंद्र प्रसाद सौ जातुकर्ण गोत्रः रमेश चंद्र पांडा सालिसाना गोत्रः शीतल काम्बले कश्यप गोत्रः दिव्यांशु राय ढचोलिया गोत्रः उदित मलसरिया भारद्वाजसा गोत्रः वेगिराला अनिल कुमार अमु गोत्रः परज विद्यार्थी कश्यप गोत्रः रामचंद्र के नागुला गोत्रः सिरापु प्रदीप रेड्डी पेरेला गोत्रा मेथुकुमल्ली वरप्रसाद राव पाशुपुनोल्ला गोथराम गोत्रः तिरुमल्ला सेठी रामाराव कौंडिन्य गोत्रः वांगा मोहन गौड़ सांडिल्य गोत्रः कुणाल अंतानी कश्यप गोत्रः बाघवान दास मलकानी पैदिपाला गोत्रः सूर्यनारायण साई गोत्रः पद्मनाभन गोपालन एलिसेटला गोत्रः आनंद केदारनाथ बच्चस गोत्रः सौदामिनी दास कश्यप गोत्रः नरेंद्र बेहरी वच्चस गोत्रः शुभदा दास गहिर गोत्रः होशियार सिंह जमदग्नि गोत्रः चंद्रहास हरि नाइक कुरुनीला गोत्रः सत्यनारायण सावर्ण गोत्रः मनीषा तिवारी वत्स गोत्रः अमित कुमार झा अमु गोत्रः मूसु नूरी वेंकटेश्वर राव कौंडिन्य गोत्रः किरण बत्तुला पुप्पल्ला गोत्रः टी राजाराम मोहन राय अमु गोत्रः आशीष कुमार बकाया कश्यप गोत्रः श्री हंसराज नागस्य गोत्रः सतव्रत साहू श्रीवत्स गोत्रः। प्रजक्ता राय बागी अमु गोत्र शेफाली समदरिया श्रीवत्स गोत्र तिरुमल्लाई नल्लान चक्रवर्ती रंगराजन द्विगोसेवा सवर्ण गोत्र अनुराग पांडे कौशिक गोत्र प्रसाद पाठक कश्यप गोत्र जगन्नाथ बनकर सांडिल गोत्र आकाश त्रिपाठी देवल आचार्य गोत्र वरुण राजे विष्णु गोत्र विश्वनाथ हेगड़े कश्यप गोत्र एच वेंकटप्पा वशिष्ठ ब्राह्मण गोत्र प्रदीप कुमार सांडिल गोत्र अनिर्वाण बनर्जी गुज्जल गोत्र कप्पल वेंकटेश्वरलु सांडिल गोत्र अनिर्वाण बनर्जी सांडिल गोत्र अनिर्वाण बनर्जी। सांडिल गोत्र अजित बनर्जी कौशल गोत्र गौरव मेहरोत्रा कौंडिन्य गोत्र पंडुलीय सुबराय पाई कौंडिन्य गोत्र पंडुलिक सुब्बराय पाई सांडिल गोत्र नारायण मुकुंद कोलंबकर जामवंत गोत्र रणजीत बालकृष्ण खानविलकर अमुक गोत्र प्रकाश बराज अमुक गोत्र पूनम वरडेजा। अमुक गोत्र पूनम बडेजा कौशल गोत्र अनिरुद्ध अमुक गोत्र भारत बेरागदन्ना कश्यप गोत्र पी विजय कुमार अमुक गोत्र थियागराजन are Kaushik गोत्र हर्षल एंड पूर्वी त्रिवेदी अमुक गोत्र राघवेंद्र राव उम्मलनेनी कश्यप गोत्र दीनू एंटोनी बिरला गोत्र आवाला पांडुरंगाराव गोपानी गोत्र अनिल खोले भारद्वाज गोत्र शिवकुला वेंकट साई प्रमोद शर्मा नीतुंडिलासा गोत्र नेमानी उमा देवी भारद्वाज गोत्र जितेंद्रनाथ चतुर्वेदी कश्यप गोत्र अशोक पाटिल कश्यप गोत्र देवन रियान जोसेफ कुत्सस गोत्र प्रसाद नाइक हरितस्य गोत्र विनायक श्रीनिवासुपेकर धन्वंतरी गोत्र सौम्यदर्शी सेन गुप्ता सक्षम गोत्र सतीश बुद्धाजी जगताप चंद्रात्रेय गोत्र प्रकाश कुमार कश्यप गोत्र टोबी are कजमर्जिक टोब एस कैच मारचिक श्रृंगौ गोत्र पंकज नामदेव नेमाडे उपमन्यु गोत्र सौम्या त्रिवेदी पीलेटलू गोत्र वेमना हेमलता वेमना बालाजी कश्यप गोत्र विशाल झोडे भूत उपमन्यु गोत्र विद्यापति भूषण भारद्वाज गोत्र संदीप हरीश कुमार शर्मा भारद्वाज गोत्र संदीप हरीश कुमार शर्मा कश्यप गोत्र जाया महतानी वशिष्ठ गोत्र शांताबेन बडगामा भारद्वाज गोत्र मयूर श्रीधर कश्यप गोत्र जय श्री अजित कुमार पटेल वशिष्ठ गोत्र प्रकाश कुलकर्णी लखावत गोत्र रघुनाथ सिंह हाथसा कुप्पा शेट्टी गोत्र प्रवीण शिव गोत्र सरवनन बी कपिलस्य गोत्र शंकर शर्मा भारद्वाज गोत्र अनंत प्रसाद होला कश्यप गोत्र ऋषि जियानदानी हरितसा गोत्र श्रीनिवासन कश्यप गोत्र सतीश बाबू गुंडूपली वशिष्ठ गोत्र प्रमोद कुलकर्णी पशुपुनेठी गोत्र गौतम सिरीगिरी कौंडिन्य गोत्रम तलायुर कृष्णमूर्ति जयरामन कौंडिन्य गोत्र श्रीकांत भंडारकर कौंडिन्य गोत्र श्रीकांत भंडारकर कौंडिन्य गोत्र विनय वासुदेव साटम कौरव्स गोत्र जय हरेंद्र व्यास वाल्मीकि गोत्र संतोष चंद्र कटराव मानकोशकर पैदीपाला गोत्र अब्बी रेड्डी सूर्यनारायण सत्यनारायण वरप्रसाद कश्यप गोत्र प्रफुल्ल निम्बालकर पैडीपाला गोत्र अक्की रेड्डी वरप्रसाद कश्यप गोत्र विप्लव प्रशांत कश्यप गोत्र विक्रम विठल कोचरेकर कश्यप गोत्रः शुभी भटनागर। नागस्य गोत्रः नीलाद्रि विहारी राउट कश्यप गोत्रः प्रशांत are अमीन भारद्वाज गोत्रः रीमा महेंद्र जोशी कश्यप गोत्रः मृगेश अंबालाल पटेल सांडिल गोत्र बितान चक्रवर्ती कौंडिन्यस्य गोत्रः ठाठा वेंकट कल्याण राम कपिल गोत्रः अरमान सिंह गोयल गोत्रः आशुतोष अरुण गुप्ता कश्यप गोत्रः सुभाष कुमार भारत वत्स गोत्रः प्रताप सिंह किशन सिंह ठाकुर कश्यप गोत्रः पारुल सक्सेना द्विगौ सेवा गौतम गोत्रः मनोहर नंजुदियाह अमो गोत्रः कुलभूषण पय्याडे भारद्वाज गोत्रः अवनीश असवाल विपरला गोत्रः विजय चंद्र अलापति गर्ग गोत्रः संगीता देवगवांका विशाकम नक्षत्रम रणजीत राजेश शिवा गोत्रः जगदीश के एस पाला गोत्रः प्यासई राम बंसल गोत्रः डॉक्टर माखनलाल अग्रवाल कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः रमेश दत्त दीक्षित विपरला गोत्रः मूलपुरी वेंकटरंगा प्रसाद आत्र्यशा गोत्रः पुरुषोत्तम राजू सारिकोंडा मघम नक्षत्रम शीला संजीव शिवा गोत्रः बालाजी पिल्लई गौतम गोत्रः अजय कुमार दुबे धनंजय गोत्रः चेतन सामंत गोविंदा गोत्रः मंजुला जगदीश पुण्यश्री भारद्वाज गोत्रः राजेंद्र कुमार जोशी वशिष्ठ गोत्रः नरसिंह राव बदीरदिन्नी। मोइंगुदाइया गोथराम गोत्रः अरुण कुमार दुरई राजन कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः चारु त्यागी कैम गोत्रः गोपाल कैम खेमका गोत्रः श्रीनाथ खेमका कश्यप गोत्रः विजय बाबने माणक भंडारी गोत्रः करुण नाइट राबा कश्यप गोत्रः गणपति शंकरण अग्नि गोत्रः शालू शर्मा कश्यप गोत्रः रश्मि उमाशंकर तिवारी कौशिक गोत्रः शेखर तलवलकर कश्यप गोत्रः शैलजा हेगड़े कौशिक गोत्रः रंजन पटनायक कश्यप गोत्रः गोपाल भूटानी मट्यारी और नुखतन्ना गोत्रः विजय नरवानी पांडु ऋषि गोत्रः संतोष गंगोने अत्रि गोत्रः अमित राणा चेनोला गोत्रम सूर्यप्रकाश चेरुकुपल्ली कश्यप गोत्रः गोपीनाथ एच कश्यप गोत्रः राजेंद्र प्रसाद सौ जातुकर्ण गोत्रः रमेश चंद्र पंडा सालिसाना गोत्रः शीतल काम्बले पंचगौ सेवा कश्यप गोत्रः दिव्यांशु राय ढचोलिया गोत्रः उदित मलसरिया भारद्वाजसा गोत्रः बोगिराला अनिल कुमार अमु गोत्रः परज विद्यार्थी कश्यप गोत्रः रामचंद्र के नागुला गोत्रः सिरापु प्रदीप रेड्डी पेरेला गोत्रः मेथुकुमल्ली वरप्रसाद राव पाशुपुनोला गोथराम गोत्रः तिरुमल्ला सेठी रामाराव कौंडिन्य गोत्रः वांगा मोहन गौड़ सांडिल गोत्रः कुणाल अंतानी कश्यप गोत्रः बाघवान दास मलकानी पैदीपाला गोत्रः सूर्यनारायण साई प्रसाद साई गोत्रः पद्मनाभन गोपालन एलिसेटला गोत्रः आनंद केदारनाथ बच्चस गोत्रः सौदामनी दास कश्यप गोत्रः नरेंद्र बेहरी बच्चस गोत्रः शुभदा दास गहिर गोत्रः होशियार सिंह गहिर गोत्रः होशियार सिंह जमदग्नि गोत्रः चंद्रहास हरि नाइक कुरुनिल्ला गोत्रः सत्यनारायण सावर्ण गोत्रः मनीषा तिवारी वत्स गोत्रः अमित कुमार झा अमु गोत्रः मुसुनूरी वेंकटेश्वर राव कौंडिन्य गोत्रः किरण बत्तूला पुप्पला गोत्रः टी राजा राम मोहन राय। अमुक गोत्र आशीष कुमार बकाया द्विगौ सेवा कश्यप गोत्र श्री हंसराज नागस्य गोत्र सतव्रत साहू श्रीवत्स गोत्र प्रजक्ता राय बागी अमुक गोत्र शेफाली समदरिया श्रीवत्स गोत्र तिरुमल्लाई नल्लान चक्रवर्ती रंगराजन द्विगौ सेवा सवर्ण गोत्र अनुराग पांडे कौशिक गोत्र प्रसाद पाठक कश्यप गोत्र जगन्नाथ बनकर सांडिल गोत्र आकाश त्रिपाठी देवल आचार्य गोत्र वरुण राजे विष्णु गोत्र विश्वनाथ हेगड़े कश्यप गोत्र एच वेंकटप्पा वशिष्ठ ब्राह्मण गोत्र प्रदीप कुमार सांडिल गोत्र अनिर्बान बनर्जी गुज्जल गोत्र कप्पल वेंकटेश्वरलु सांडिल गोत्र अनिर्वाण बनर्जी सांडिल गोत्र अनिर्वाण बनर्जी सांडिल गोत्र अजित बनर्जी कौशल गोत्र गौरव मेहरोत्रा कौंडिन्य गोत्र पुंडलिक सुब्बराय पाई कौंडिन्य गोत्र पंडुलिक सुब्बराय पाई सांडिल गोत्र नारायण मुकुंद कोलंबकर जामवंत गोत्र रणजीत बालकृष्ण खानविलकर अमुक गोत्र प्रकाश बराज अमुक गोत्र पूनम बडेरा कौशल गोत्र अनिरुद्ध अमुक गोत्र भारत वेराग दन्ना कश्यप गोत्र पी विजय कुमार अमुक गोत्र थियागराजन आर्य कौशिक गोत्र हर्षल एंड पूर्वी त्रिवेदी अमुक गोत्र राघवेंद्र राव उम्मलनेनी कश्यप गोत्र दीनू एंटोनी बिरला गोत्र आवाला पांडु रंगाराव गोपानी गोत्र अनिश खोले भारद्वाज गोत्र चिवकुला वेंकट साई प्रसाद शर्मा नीतुंडीलासा गोत्र नेमानी उमा देवी वाल्मीकि गोत्र दिलन मस्ताकर कुशकुश गोत्र मनोज पांडे अमुक गोत्र उडाई प्रसाद सिंह कश्यप गोत्र अय्यप्पन नायर भारद्वाज गोत्र गिरीश बोरा पूगुनूरु गोत्र पी रामकृष्ण शिव गोत्र पद्म एस अमृत फ्रैंक चंदाकुला गोत्र राधा कृष्णय्या बाचू शिवा गोत्र गणेश कंडासामी कश्यप गोत्र वसंत राम जी नाइक कौशिक गोत्र गौरव कपूर अत्रे गोत्र रवि करले वंसल गोत्र सुशांत प्रकाश बंसल कश्यप गोत्र शतविशा नक्षत्र थिया डिसूजा फिलिप जोसेफ कश्यप गोत्र ऋषि जियानदानी कश्यप गोत्र शक्तिधर कश्यप गोत्र गैब्रियला पैडिपाला गोत्र कोटारी साई संतोष अमुक गोत्र श्रीनिवास देवता कश्यप गोत्र प्रदीप पावले कश्यप गोत्र तान्या होप कश्यप गोत्र नलिनी दिगंबर होनराव अमुक गोत्र दिगंबर मारुति होनराव वत्स नक्षत्र उत्तराषाढ़ा लग्न मेष राशि मकर अनिर्वाण चक्रवर्ती अमुक गोत्र द्विगु सेवा अमुक गोत्र नवीन गैब्रियल कौशिक गोत्र रंजन पटनायक अमुक गोत्र सूर्य नारायण गर गोत्र प्रभु दयाल रुंगटा शिवा गोत्र कार्तिकेयन एल कुशाल गोत्र रमित कपूर कश्यप गोत्र रोहित दीपक मध्यान्ह भारद्वाज गोत्र अश्विनी नक्षत्र मेष राशि सत्यनारायण भारद्वाज गोत्र राजा राव। एतेषां जजमानानां दैहिक दैविक भौतिक सर्वविध कल्याणार्थं समस्त पितॄणाम् अक्षय्य लोक प्राप्त्यर्थम् अद्य नानाविध प्रकारेण गोसेवा कर्म अहम करिष्ये। ओम गाओ मे मामृतः सन्तु, गाओ मे सन्तु पिशतः, गाओ मे हृदय सन्तु, गो मध्ये वसाम्यहम्। ओम गोभ्यो नमः, ओम गोभ्यो नमः, ओम गोभ्यो नमः, ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः। आज देवधाम के माध्यम से आप लोगों के परम कल्याण और आपके पितरों के उद्धार हेतु आज देवधाम काशी में जो गो सेवा करा रहा है, यह अत्यंत ही महत्वपूर्ण है। इसका महत्व देवर्षि भी नहीं कर सकते हैं, सहस्त्रधारा सहस्त्रमुख से भी नहीं हो सकता है, क्योंकि आज का जो गो सेवा है यह अनंत पुण्यकारी है और इससे आप लोगों का इच्छित कार्य की पूर्ति होती है और आपके पितरों का अवश्यमेव गोलोक में वास होता है, जिससे पितृ प्रसन्न होकर आप लोगों को मनचाहा वर देते हैं। यह काम देवधाम ही करा सकता है, बाकी किसी के बस का नहीं है। इसलिए आप लोग देवधाम से जुटे रहें और ऐसे शुभ कर्म को करते रहें जिसके आपका कल्याण हो। ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः, ओम शाम्ब सदाशिवाय नमः, ओम शाम्ब सदाशिवाय नमः, ओम शाम्ब सदाशिवाय नमः। नमः पार्वती पतये, हर हर महादेव। मंगलम भगवान विष्णु, मंगलम गरुड़ध्वज, मंगलम पुंडरीकाक्ष, मंगलाय तनो हरिः। आज देवधाम आप लोगों के परम कल्याण और आप लोगों के पितरों के गंगा लोक में, विष्णु लोक में जाने के लिए देवधाम आज दीपदान करा रहा है, जिससे कि आपके पितरों की मुक्ति हो। क्योंकि गंगा गंगेति जो ब्रूयात् यो जनानाम सतैरपि मुच्यते सर्वपापेभ्यो विष्णु लोकम प्रेक्षति। गंगा गंगा शब्द जो शतजोजन दूर से भी बोलता है, उसके बोलने मात्र के प्रभाव से वह विष्णु लोक में चला जाता है। तो आज आप लोगों के नाम और गोत्र से आप लोगों के पितरों के उद्धार हेतु देवधाम दीपदान गंगा जी में करा रहा है। तो काशी में दीपदान करने मात्र से ही यहाँ त्रैलोक्य यानी तीनों लोक के देवता, तीनों लोक के देवता मतलब द्विलोक के विष्णु, मध्यलोक के ब्रह्मा और पृथ्वी लोक के शिव, तीनों प्रसन्न हो जाते हैं और आप लोगों का परम कल्याण हो जाएगा, आप लोग आपके पितरों का उद्धार हो जाएगा। अब आप लोगों के नाम गोत्र से गंगा जी में दीपदान होना प्रारंभ हो रहा है। ओम विष्णोर विष्णोर विष्णो श्रीमद्भगवतो महापुरुषस्य विष्णु आज्ञा प्रवर्तमानस्य अद्य श्री ब्रह्मणो अहनि द्वितीय प्रहरार्धे भूर्लोके जम्बूद्वीपे भारतवर्षे भरतखंडे आर्यावर्ते के देशांतर्गत अविमुक्त वाराणसी क्षेत्रे आनंदवने महाश्मशाने गौरीमुखे त्रिकंटक विराजिते भगवती भागीरथ्याः उत्तरवाहिन्याः पश्चिम तटे प्रभवादिषष्ठी संवत्सराणां मध्ये कालयुक्त नामाब्द संवत्सरे श्री सूर्य दक्षिणायने वर्षा ऋतौ महामांगल्य प्रथमाशानां मासोत्तमे मासे पुण्य पवित्र मासे आश्विन मासे शुभे कृष्णपक्षे द्वादश्यां शुभ पुण्य ध्रुवासर सुवासरान्वितायाम् अमुगोत्रः रतन हरि जमातिया मार्कंडे गोत्रः सिद्धनाथी वरा श्रीनिवास कौशिकाशा गोत्रः निकिता रीतिका कश्यप गोत्रः अभिषेक भगवतिया कश्यप गोत्रः मनोज नायर वाल्मीकि गोत्रः तुषार काले वाल्मीकि गोत्रः दिलन मस्ताकर वत्स गोत्रः विवेक सिंह कश्यप गोत्रः ऋषि जियान दानी रेचरला गोत्रः रविंद्र बाबू कुगंती कैलाशा गोत्रः राशि गुप्तन कश्यप गोत्रः अंशुमान कंकन विष्णु गोत्रः कूलाकड़ा जयकुमार कश्यप गोत्रः मंजरी चौधरी वशिष्ठ गोत्रः सचिन सोम कुमार कश्यप गोत्रः ऋषि जियान दानी अमु गोत्रः श्रीनिवास कूड़वा कपिलस्य गोत्रः शंकर शर्मा भारद्वाज गोत्रः गणेश हरिहरन विश्वामित्र गोत्रः प्रीतम वैधुन कृष्णा सिंह मैड राजपूत गोत्रः, मनदीप सिंह डलाब गोत्रः, कुलदीप कुमार भाम्बरी विष्णु गोत्रः, वेंकट प्रसाद बाला कृष्णन सिंघल गोत्रः, रेणु गुप्ता कश्यप गोत्रः, स्वरूप शिवा गोत्रः, पिंटू देवनाथ अमु गोत्रः, अनिता काठे मौदगल्य गोत्रः, श्री हर्ष वंसल गोत्रः, मनोज कुमार झुंझुनवाला कश्यप गोत्रः, धारक गिरी त्रय दीपम कश्यप गोत्रः, उत्तरा भाद्रपद नक्षत्र श्री संजीव कट्टरमल पोगुनोला गोत्रः, जनार्दन रेड्डी शिवा गोत्रः, उमा देवी शिव गोत्रः, शुंकारी नरसिंहराव कश्यप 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 गोत्रः, योगेश शंकर नाइक कश्यप गोत्रः, देवाशीष मिश्रा नागस्य गोत्रः, संतानु कुमार मोहंती अमुक गोत्रः, तुक्काराम गहलोत गोत्रः, कविता बिश्नोई कश्यप गोत्रः, तान्या होप शिवा गोत्रः, टी पलानी कुमार अमुक गोत्रः, अनिता काठे मांडव्य गोत्रः, परीक्षित अब्बा साहेब महांकाल हरिवंशी गोत्रः, कविता वर्धक ब्रह्मर्षि गोत्रः, एम.एस. शास्त्री सनातन गोत्रः, कृष्ण कुमार आचार्य अत्रि गोत्रः, महेंद्र यादव कौशिक गोत्रः, श्री जगन्नाथ धूलाजी ठाकुर कश्यप गोत्रः, अभिषेक गुहा कश्यप गोत्रः, राधाजी कला महर्षि गोत्रः, विजय कुमार एम सांडिल गोत्रः, भास्कर भावल अमु गोत्रः, सगन भुजबल कश्यप गोत्रः, देवाशीष मिश्रा अत्रि गोत्रः, अंशुल कुमार कश्यप गोत्रः, सुमन बोरगोहेन मंजल गोत्रः, दोड्डा थिमैया वत्स गोत्रः, मधु नागेंद्र शर्मा वशिष्ठ गोत्रः, सिद्धार्थ देसाई कश्यप गोत्रः, आशानंद बामनराव नागदीवे वाधुलस गोत्रः, शरद कुमार शिष्ट कटियार गोत्रः, विनीता कुमारी असरी गोत्रः, ईश्वरचंद्र शर्मा आत्रेय गोत्रः, चंद्रकांत रथ कश्यप गोत्रः, सत्येंद्र राय कश्यप गोत्रः, रोहित दीपक मध्यान वत्स गोत्रः, मंजू सलवान विश्वधरसा ऋषि गोत्रः, नागराजू कंधुकुरी मानक भंडारी गोत्रः, किशनलाल माथुर अत्रि गोत्रः, जनक हरेंद्र सिंह कश्यप गोत्रः, मधुसूदन व्यास कश्यप गोत्रः, आकाश नेता साहू कश्यप रोहिणी नक्षत्र कसा गोत्रः, कल्पना ग्रोवर गौतम गोत्रः, संदीप पांडा पराशर गोत्रः, श्री वैभव पाटिल कश्यप गोत्रः, अभिषेक जायसवाल अच्युतानंद गोत्रः, विश्वनाथ दास श्री वस्तु पुरुष महर्षि गोत्रः, चेनुमल्ला शिवा कुमार पौगुनोला गोत्रः, तरुण कुमार सांख्यावंश गोत्रः, एकनाथ हीरामन निगमडे भरद्वाज गोत्रः, संग्राम केसरी राउत राय शिवा गोत्रः, पुट्टारामा शिवा गोत्रः, कार्तिकेयन एल विश्वामित्र गोत्रः, समर कुमार मित्रा शिवा गोत्रः, कार्तिकेयन एल त्रय दीपकम कौंडिन्यसा गोत्रः, ठाठा वेंकट कल्याण राम पैदिपाला गोत्रम, रामाकृष्ण राव सनातन विश्वकर्मा गोत्रः, नशः देवन कौशल गोत्रः, राकेश कपूर कश्यप गोत्रः, कुलदीप कुमार तंदो भारद्वाज गोत्रः, लालिमा पाठक वशिष्ठ गोत्रः, अमित कुमार कक्कड़ सांडिल गोत्रः, विश्वजित बनर्जी अत्रि गोत्रः, विंध्याचल यादव सांडिल गोत्रः, पूर्णेन्दु दत्त अत्रि गोत्रः, निखिल छतरोडिया पराशर गोत्रः, सुशील कुमार पांडे अत्रि गोत्रः, नवलदीप पठानिया कश्यप गोत्रः, धर्मेश पारेख क्याशप गोत्रः, हेमंत ऋत्विक जयलक्ष्मी लीला मौदगल्य गोत्रः, सुनील सांडिल गोत्रः, पिनाकी दत्त विश्वामित्र गोत्रः, अच्युत मल्ल्या वर्धक ब्रह्मर्षि गोत्रः, एम.एस.एन. शास्त्री भडोलिया गोत्रः, राहुल सैनी श्रीवत्सवा गोत्रः, चेन्नो ज्वाला अनंत स्वामी कौशल गोत्रः, रवि अरोरा। कश्यप गोत्रः रंजन उत्तम सिरोडकर कश्यप गोत्रः याशिका कत्याल श्रीवत्स गोत्रः अस्मिथा जी कश्यप गोत्रः नामदेव कदम भारद्वाज गोत्रः अभिषेक धार शिव गोत्रः रवि वीरप्पन छेदीलाल गोत्रः रणजीत कुमार सिन्हा अमु गोत्रः मीना छगन भुजबल कौंडिन्यस्या गोत्रः ठाठा वेंकट कल्याण राम अग्नि गोत्रः शालू शर्मा कौंडिन्य गोत्रः अरविंद पांडुरंग नाडकर्णी कपिलस्य गोत्रः नवीन शर्मा कश्यप गोत्रः भरत कांति भाई मिस्त्री रेणुका गोत्रः चंद्रशेखर मुरुगेश यावगल चामुंडा गोत्रः कुमांडराई द्विदीपदानम कौशिक गोत्रः सुदर्शन सिंह शांताकुला गोत्रः थल्ला श्रीनिवास भूरियावरा गोत्रः किशन महेश स्वामी सोलाला गोत्रः मंडला सेना रेड्डी हिंदोयार गोत्रः दल गविंदा मोहांता कश्यप गोत्रः रोहित दीपक मध्यान शिवा गोत्रः नटराजन भानुमति कपिलस्य गोत्रः नवीन शर्मा कश्यप गोत्रः ऋषि जियान दानी कपिलस्य गोत्रः शंकर शर्मा गौतम गोत्रः विजय कुमार मिश्रा नबिल्ला गोत्रः CS Sameer Shetty हरिथासा गोत्रः जलांधर एम शुक्ला गोत्रः सुरेंद्र परीदा कश्यप गोत्रः ऋषि जियान दानी सांडिल गोत्रः कमल कुमार घोष कश्यप गोत्रः सतीश बाबू गुंडूपल्ली वशिष्ठ गोत्रः प्रमोद कुलकर्णी कौंडिन्य गोत्रम तलायुर कृष्णमूर्ति जयरामन कौंडिन्य गोत्रः श्रीकांत भंडारकर कौंडिन्य गोत्रः श्रीकांत भंडारकर भारद्वाज गोत्रः विघ्नेश अनिरुद्ध कार्तिक भारद्वाज गोत्रः VN Kartik Kaundinya गोत्रः विनय वासुदेव साटम भारद्वाज गोत्रः सतीश कुमार चित्तारी कौरव्स गोत्रः जय हरेंद्र व्यास चतुः दीपदानम पैदिपाला गोत्रः अब्बी रेड्डी सूर्य वेंकट सत्यनारायण वरप्रसाद पैडिपाला गोत्रः अक्की रेड्डी वरप्रसाद कश्यप गोत्रः पूजा गुरुदत्त गुप्ते कश्यप गोत्रः विप्लव प्रशांत कश्यप गोत्रः विक्रम विठल कोचरेकर सौकलीन गोत्रः सुदीप्त घोष ब्रह्माणी गोत्रः योगेश पांचाल भारद्वाज गोत्र मीन राशि उत्तरा भाद्रपद नक्षत्र बीजाय कुमार मिश्रा रेणुका गोत्र गिरिजाम्बिके कश्यप गोत्र प्रशांत are अमीन भारद्वाज गोत्र रीमा महेंद्र जोशी कश्यप गोत्र मृगेश अंबालाल पटेल कश्यप गोत्र राकेश माथुर भारद्वाज गोत्र कृष्ण कुमार सिंह कौंडिन्यस्य गोत्र ठाठा वेंकट कल्याण राम कपिल गोत्र अरमान सिंह गोयल गोत्र आशुतोष अरुण गुप्ता कश्यप गोत्र सुभाष कुमार भारज कश्यप गोत्र सुभाष अरोड़ा वत्स गोत्र प्रताप सिंह किशन सिंह ठाकुर गौतम गोत्र मनोहर नंजुंदियाह अत्रि गोत्र गौतम भुटैया अमुक गोत्र कुलभूषण पयाडी भारद्वाज गोत्र अवनीश असवाल गर गोत्र संगीता देवगावांका कश्यप गोत्र सुहास रामचंद्र आम्बावकर विशाखम नक्षत्रम रणजीत राजेश शिवा गोत्र जगदीश के एस पाला गोत्र प्यासीराम कोडुल्ला गोत्र याला रविंद्र रेड्डी बंसल गोत्र डॉक्टर मखनलाल अग्रवाल कश्यप गोत्र समृद्धि दुबे वत्स गोत्र रमेश दत्त दीक्षित कश्यप गोत्र सौरभ मनचंदा मघम नक्षत्रम शीला संजीव शिवा गोत्र बालाजी पिल्लई गौतम गोत्र अजय कुमार दुबे नागेश्वर गोत्र रामाकृष्ण पटनायक धनंजय गोत्र चेतन सामंत भारद्वाज गोत्र राजेंद्र कुमार जोशी वशिष्ठ गोत्र नरसिंह राव बदीर दिन्नी मोइंगुदाइया गोथराम गोत्र अरुण कुमार दुरई राजन कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः चारु त्यागी खेमका गोत्रः श्रीनाथ खेमका कश्यप गोत्रः विजय बावने मांडक भंडारी गोत्रः करुण नाइट राबा कश्यप गोत्रः गणपति शंकरण अग्नि गोत्रः शालू शर्मा कश्यप गोत्रः रश्मि उमाशंकर तिवारी कौशिक गोत्रः शेखर तलवलकर कश्यप गोत्रः कपिल सजनानी कौशिक गोत्रः रंजन पटनायक कश्यप गोत्रः गोपाल भूटानी कश्यप गोत्रः राकेश एल आस्था अक्षरी गोत्रः सचिन रामोजी राव कटिका मट्यारी और नुख तन्ना गोत्रः विजय नरवानी अत्रि गोत्रः अमित राणा कश्यप गोत्रः नीगना रोहित पंचाल जमदग्नि गोत्रः विश्वास दत्तात्रेय मूले कश्यप गोत्रः गोपीनाथ एच सालिसाना गोत्रः शीतल काम्बले मूनुगोटला गोत्रः मोवा वेंकट सांबा शिवा राव धचूलिया गोत्रः उदित मलसरिया भारद्वाजसा गोत्रः बोगीराला अनिल कुमार कश्यप गोत्रः रामचंद्र के नागुला गोत्रः सिरापू प्रदीप रेड्डी कश्यप गोत्रः रवि पार्थसारथी कौंडिन्य गोत्रः वांगा मोहन गौड़ सांडिल्य गोत्रः कुणाल अंतानी पैदिपाला गोत्रः कश्यप गोत्रः बाघवान दास मलकानी पैदिपाला गोत्रः सूर्यनारायण एली सेठला गोत्रः आनंद केदारनाथ बच्चस गोत्रः सौदामिनी दास बच्चस गोत्रः शुभदा दास गहिर गोत्रः होशियार सिंह गहिर गोत्रः होशियार सिंह कश्यप गोत्रः नीतीश सक्सेना जमदग्नि गोत्रः चंद्रहास हरिनायक कुरुनिल्ला गोत्रः सत्यनारायण सावण गोत्रः मनीषा तिवारी कौंडिन्य गोत्रः किरण बत्तुल्ला पुप्पला गोत्रः टी राजाराम मोहन राय कश्यप गोत्रः श्रीहंस राय नागस्य गोत्रः सतव्रत साहू श्रीवत्स गोत्रः तिरुमल्लाई नल्लान चक्रवर्ती रंगराजन द्विदीपदानम श्रवण गोत्रः अनुराग पांडे कौशिक गोत्रः प्रसाद पाठक कश्यप गोत्रः नील गोयल गोत्रः आशुतोष अरुण गुप्ता देवल आचार्य गोत्रः वरुण राजी वशिष्ठ ब्राह्मण गोत्रः प्रदीप कुमार सांडिल गोत्रः अनिर्वाण बनर्जी गुज्जल गोत्रः कप्पल वेंकटेश्वरलु सांडिल गोत्रः अनिर्बाण बनर्जी सांडिल गोत्रः अनिर्बाण बनर्जी सांडिल गोत्रः अजित बनर्जी कौशल गोत्रः गौरव मेहरोत्रा कौंडिन्य गोत्रः पुंडलिक सुब्बराय पाई कौंडिन्य गोत्रः पुंडलिक सुब्बराय पाई सांडिल गोत्रः नारायण मुकुंद कोलंबकर जाम्बवंत गोत्रः रणजीत बालकृष्ण खानविलकर अमु गोत्रः प्रकाश बराज भारद्वाज गोत्रः पद्मिनी रविंद्रनाथ अमु गोत्रः पूनम वडीरा कौशल गोत्रः अनिरुद्ध अमु गोत्र पंचदीपदानम अमु गोत्रः भारत वीरागदन्ना कौशिक गोत्रः हर्षल एंड पूर्वी त्रिवेदी अमु गोत्रः राघवेंद्र राव उम्मलनेनी कश्यप गोत्रः दीनू एंटोनी बिरला गोत्रः अवाला पांडुरंगाराव शिवा गोत्रः नारायण गोपानी गोत्रः अनिश खोले भारद्वाज गोत्रः नमिता भटनागर भारद्वाज गोत्रः जितेंद्रनाथ चतुर्वेदी कश्यप गोत्रः अशोक पाटिल कश्यप गोत्रः देवन रियान जोसेफ कुत्सस गोत्रः प्रसाद नाइक हरितस्य गोत्रः विनायक श्रीनिवास सुपेकर धन्वंतरी गोत्रः सौम्यदर्शी सेन गुप्ता चंद्रत्रयाय गोत्रः प्रकाश कुमार कश्यप गोत्रः टी बी आज काकजमर्जिक टोब एस कैच मारचिक कछवाह गोत्रः अंजलि श्रृंगव गोत्रः पंकज नामदेव नेमाडे व्यास गोत्रः। चंद्रशेखर व्यास गोत्र चंद्रशेखर भारद्वाज गोत्र संदीप हरीश कुमार शर्मा भारद्वाज गोत्र संदीप हरीश कुमार शर्मा कश्यप गोत्र जाया महतानी भारद्वाज गोत्र मयूर श्रीधर उपमन्यु गोत्र सूचक जानी कपिलस्य गोत्र शंकर शर्मा गौतम गोत्र विजय कुमार मिश्रा नाविल्ला गोत्र CS Sameer Shetty हरिथासा गोत्र जालंधर एस शुक्ला गोत्र सुरेंद्र परिदा कश्यप गोत्र ऋषि जियंदानी सांडिल गोत्र कमल कुमार घोष कश्यप गोत्र सतीश बाबू गुंडूपल्ली वशिष्ठ गोत्र प्रमोद कुलकर्णी कौंडिन्य गोत्रम तलायुर कृष्णमूर्ति जयरामन कौंडिन्य गोत्र श्रीकांत भंडारकर कौंडिन्य गोत्र श्रीकांत भंडारकर भारद्वाज गोत्र विघ्नेश अनिरुद्ध कार्तिक भारद्वाज गोत्र VN Kartik Kaundinya गोत्र विनय वासुदेव साटम भारद्वाज गोत्र सतीश कुमार चित्तारी कौरव गोत्र जय हरेंद्र व्यास पैदीपाला गोत्र अब्बी रेड्डी सूर्य वेंकट सत्यनारायण वरप्रसाद पैदीपाला गोत्र अक्की रेड्डी वरप्रसाद कश्यप गोत्र पूजा गुरुदत्त गुप्ते कश्यप गोत्र विप्लव प्रशांत कश्यप गोत्र विक्रम विट्ठल कुचरीकर शौकलनी गोत्र सुदीप्त घोष ब्रह्माणी गोत्र योगेश पांचाल भारद्वाज गोत्र मीन राशि उत्तरा भाद्रपद नक्षत्र विजय कुमार मिश्रा रेणुका गोत्र गिरिजाम्बिके कश्यप गोत्र प्रशांत are अमीन भारद्वाज गोत्र रीमा महेंद्र जोशी कश्यप गोत्र मृगेश अंबालाल पटेल कश्यप गोत्र राकेश माथुर भारद्वाज गोत्र कृष्ण कुमार सिंह कौंडिन्यस्य गोत्र ठाठा वेंकट कल्याण राम कपिल गोत्र अरमान सिंह गोयल गोत्र आशुतोष कुमार गुप्ता कश्यप गोत्र सुभाष कुमार भारज कश्यप गोत्र सुभाष अरोड़ा वत्स गोत्र प्रताप सिंह किशन सिंह ठाकुर गौतम गोत्र मनोहर नंजुंदिया अत्रि गोत्र गौतम भूटैया भारत अमुक गोत्र कुलभूषण पयाडी भारद्वाज गोत्र अवनीश असवाल गर गोत्र संगीता देवो गावांका कश्यप गोत्र सुहास रामचंद्र आम बावकर विशाखम नक्षत्रम रणजीत राजेश शिवा गोत्र जगदीश KS पाला गोत्र व्यासई राम कोडुल्ला गोत्र याला रविंद्र रेड्डी वंसल गोत्र डॉक्टर माखनलाल अग्रवाल कश्यप गोत्र समृद्धि दुबे वत्स गोत्र रमेश दत्त दीक्षित कश्यप गोत्र सौरभ मनचंदा मघम नक्षत्रम शीला संजीव शिवा गोत्र बालाजी पिल्लई गौतम गोत्र अजय कुमार दुबे नागेश्वर गोत्र रामाकृष्ण पटनायक धनंजय गोत्र चेतन सामंत भारद्वाज गोत्र राजेंद्र कुमार जोशी वशिष्ठ गोत्र नरसिंह राव बदेर दिन्नी मरुंगुदाया गोथराम गोत्र अरुण कुमार दूरई राजन कश्यप गोत्र समृद्धि दुबे वत्स गोत्र चारु त्यागी खेमका गोत्र श्रीनाथ खेमका कश्यप गोत्र विजय बावने माणक भंडारी गोत्र करुण नाइट्राबा कश्यप गोत्र गणपति शंकरण कश्यप गोत्र शालू शर्मा कौशिक गोत्र रश्मि उमाशंकर तिवारी कौशिक गोत्र शेखर तलवलकर कश्यप गोत्र कपिल सजानी कौशिक गोत्र रंजन पटनायक कश्यप गोत्र गोपाल भूटानी कश्यप गोत्र राकेश एल आस्था अक्षरी गोत्र सचिन रामोजी राव कटिका मट्यारी और नुखतन्ना गोत्र विजय नरवानी अत्रि गोत्र अमित राणा कश्यप गोत्र जिगना रोहित पांचाल जमदग्नि गोत्र विश्वास दत्तात्रय मूले कश्यप गोत्र गोपीनाथ एच सालिसाना गोत्र शीतल कांबले मुनि गोटला गोत्र मोवा वेंकट सांबा शिवाराव ढचोलिया गोत्र उदित मल सरिया भारद्वाज गोत्र वो गिराला अनिल कुमार कश्यप गोत्र रामचंद्र के। सिरा नागुला गोत्र, सिरापू प्रदीप रेड्डी, कश्यप गोत्र, रवि पार्थ सारथी, कौंडिन्य गोत्र, वंगा मोहन गौड़, सांडिल गोत्र, कुनाल अंतानी, कश्यप गोत्र, बाघवान दास मलकानी, पैदीपाला गोत्र, सूर्यनारायण एलिसेटला गोत्र, आनंद केदारनाथ बच्चस गोत्र, सौदामनी दास बच्चस गोत्र, शुभदा दास गहिर गोत्र, होशियार सिंह गहिर गोत्र, होशियार सिंह कश्यप गोत्र, नितेश सक्सेना जमदग्नि गोत्र, चंद्रहास हरिनायक कुरुनीला गोत्र, सत्यनारायण सावण गोत्र, मनीषा तिवारी कौंडिन गोत्र, किरण वत्तुला पुप्पला गोत्र, टी राजाराम मोहन राय कश्यप गोत्र, श्री हंसराज नागस्य गोत्र, सत्यव्रत साहू श्रीवत्स गोत्र, तिरुमल्लाई नल्लान चक्रवर्ती रंगराजन द्विदुग्धानम श्रवण गोत्र, अनुराग पांडे कौशिक गोत्र, प्रसाद पाठक कश्यप गोत्र, नील गोयल गोत्र, आशुतोष अरुण गुप्ता देवल आचार्य गोत्र, वरुण राजे वशिष्ठ ब्राह्मण गोत्र, प्रदीप कुमार सांडिल गोत्र, अनिर्वाण बनर्जी गुज्जल गोत्र, कप्पल वेंकटेश्वरलु सांडिल गोत्र, अनिर्वाण बनर्जी सांडिल गोत्र, अनिर्वाण बनर्जी सांडिल गोत्र, अजित बनर्जी कौशल गोत्र, गौरव मेहरोत्रा कौंडिन गोत्र, पुंडलिक सुब्बराय पाई कौंडिन गोत्र, पुंडलिक सुब्बराय पाई सांडिल गोत्र, नारायण मुकुंद कोलंबकर जामवंत गोत्र, रणजीत बालकृष्ण खनविलकर अमो गोत्र, प्रकाश बराज भारद्वाज गोत्र, पद्मिनी रविंद्रनाथ अमो गोत्र, पूनम बडेरा कौशल गोत्र, अनिरुद्ध कौशिक गोत्र, भारत वीरागदन्ना कौशिक गोत्र, हर्षचरण पूर्वी त्रिवेदी अमो गोत्र, राघवेंद्र राव उम्मल नेनी कश्यप गोत्र, दीनू एंटोनी बिरला गोत्र, आवाला पांडु रंगाराव शिवा गोत्र, नारायण गोपानी गोत्र, अनीस खोले वाल्मीकि गोत्र, दिलन मस्ताकर कुसकुस गोत्र, मनोज पांडे अमु गोत्र, उड़ाई प्रताप सिंह बांधे गोत्र, हजारी बांधे अमु गोत्र, राधा कृष्ण खरू कश्यप गोत्र, अय्यप्पन नायर कश्यप गोत्र, विजय भाई रावजी भाई खाचरिया अमु गोत्र, रस बोहरी पाल भारद्वाज गोत्र, निरीश बोरा शिवा गोत्र, पिंटू देवनाथ कौशिक गोत्र, गौरव कपूर कश्यप गोत्र, अभिषेक शर्मा कश्यप गोत्र, सतविशा नक्षत्र थिया डिसूजा अमु गोत्र, फिलिप जोसेफ कश्यप गोत्र, ऋषि जियन कश्यप गोत्र, शक्तिधर कश्यप गोत्र, गैब्रियला पैडीपाला गोत्र, कोटारी साई संतोष अमु गोत्र, जयंत चक्रवर्ती कश्यप गोत्र, प्रदीप पावले कश्यप गोत्र, तान्या होप कश्यप गोत्र, नलिनी दिगंबर होनराव दिगंबर मारुति होनराव अमु गोत्र, नवीन गैब्रियल कश्यप गोत्र, पूजा गुरुदत्त गुप्ते कौशिक गोत्र, रंजन पटनायक अमु गोत्र, सत्यनारायण गर गोत्र, प्रभुदयाल रुंगटा शिवा गोत्र, कार्तिकेयन एल शिव गोत्र, मीनाक्षी आत्रेयसा गोत्र, मारविका पोनगी अनुराधा वृश्चिक अनुराधा नक्षत्र वृश्चिक राशि अमो गोत्र, पोनमगी रामशेषा श्रीधर कश्यप गोत्र, रोहित दीपक मध्यान्ह कोनपाला गोत्र, राजिदी राम रेड्डी अमु गोत्र, राजिदी वेंकटराम नरसिंह रेड्डी एतेषां जजमानानां सर्वविध कल्याणार्थम अद्य काश्यां गंगायां दीपदान कर्म अहम करिष्ये। ओम गंगे गंगेति यो ब्रूयात् जो जनानां शतैरपि मुच्यते सर्वपापेभ्यो विष्णुलोकम प्रयच्छति। आज के देवधाम के द्वारा आयोजित गंगा में दीपदान के अवसर पर जो भी जजमान भक्त आज सम्मिलित हैं, सबका यहाँ पर स्वागत है और आप लोगों के परम कल्याण हेतु देवधाम ऐसा दुर्लभ और अमूल्य कार्यक्रम करता है जिससे कि आप लोगों का कल्याण हो। आप लोग भी भगवान बाबा विश्वनाथ जी का, विश्व भगवान का ध्यान करें और बोले ओम विष्णवे नमः, ओम विष्णवे नमः, ओम विष्णवे नमः, ओम नमः शिवाय, ओम नमः शिवाय, ओम नमः शिवाय नमः पार्वती पतये हर हर महादेव। काशिकापुराधिनाथ काल भैरवम भजे। मंगलम भगवान विष्णु मंगलम गरुड़ध्वज मंगलम पुंडरीकाक्ष मंगलाय तनो हरि। आज देवधाम आप लोगों के परम कल्याण और आप लोगों के पितरों के मोक्ष हेतु काशी में बटुक ब्राह्मणों का भोजन, ऐसा उल्लेख आया है शास्त्रों में कि अन्य जगह अगरचे 100 ब्राह्मणों का भोजन करा रहे हैं और काशी में एक ब्राह्मण का भोजन करा रहे हैं तो वह बराबर फल देता है। यानी कि अन्य जगह के 100 ब्राह्मण का भोजन, काशी के एक ब्राह्मण का भोजन, काशी के 100 ब्राह्मण का भोजन एक वेदपाठी ब्राह्मण का भोजन का फल देता है और 100 वेदपाठी ब्राह्मण का भोजन एक बटुक वेदपाठी ब्राह्मण का भोजन का फल देता है। यानी कि अन्य जगह पर 1000 ब्राह्मणों को भोजन करा रहे हैं और काशी में एक बटुक वेदपाठी का भोजन करा रहे हैं तो वह फल देता है। देवधाम आप लोगों के परम कल्याण के लिए देखिए कैसे कैसे पूजन करा रहा है जिससे कि आप लोगों का कल्याण हो रहा है। आप लोग बहुत भाग्यशाली हैं कि देवधाम से जुटे हैं और देवधाम के माध्यम से ऐसे अमूल्य दुर्लभ पूजनों में सम्मिलित हो रहे हैं। यह परम कल्याण है, वो भी पितृपक्ष में। अब आप लोगों के नाम गोत्र से इन बटुक वैदिक ब्राह्मणों को भोजन कराया जा रहा है। ओम विष्णोर विष्णोर विष्णो श्रीमद्भगवतो महापुरुषस्य विष्णुवाज्ञा प्रवर्तमानस्य अद्य श्री ब्रह्मणो अहनि द्वितीय प्रहारार्धे भूतलोके जम्बूद्वीपे भारतवर्षे भरतखंडे आर्यावर्तैक देशांतर्गत अभिमुक्त वाराणसी क्षेत्रे आनंदवने महाश्मशाने गौरीमुखे त्रिकंटक विराजिते भगवती भागीरथ्याः उत्तरवाहिन्याः पश्चिम दिग्भागे परभवादि षष्ठी संवत्सराणां मध्ये कालयुक्त नामाब्द संवत्सरे श्री सूर्य दक्षिणायने वर्षा ऋतौ महामांगल्य प्रथमासानां मासोत्तमे मासे पुण्य पवित्र मासे आश्विन मासे शुभे कृष्णपक्षे द्वादश्यां शुभ पुण्यधौ वासरस्तु वासरान्वितायाम् अलिमन गोत्रः सायो विश्वासे अमुक गोत्रः रतन हरि जमातिया मार्कंडे गोत्रः सिद्धनाथी वाराह श्रीनिवास मकराना गोत्रः अशोक मेहता कौशिकाशा गोत्रः निकिता रितिका कश्यप गोत्रः मनोज नायर कश्यप गोत्रः डॉक्टर विपिन चंद्र भास्कर बोधरे कश्यप गोत्रः मंगल धर्मराय सावंत वाल्मीकि गोत्रः दिलन मस्ताकर सांदलीय गोत्रः समीर सुरेश गजा कश्यप गोत्रः ऋषि जियंदानी मार्कंडे गोत्रः सिद्धनाथी श्रीनिवास सिद्धनाथी वराह श्रीनिवास कश्यप गोत्रः अंशुमान कंकन विष्णु गोत्रः कुलाकड़ा जयकुमार विष्णु गोत्रः रघुपति व कश्यप गोत्रः मंजरी चौधरी वशिष्ठ गोत्रः सचिन सोमकुमार कश्यप गोत्रः चीना बसुमतारी अमुक गोत्रः श्रीनिवास कुड़वा कश्यप गोत्रः सुरेश कुमार सिंह कश्यप गोत्रः शैलेश नवनीत लाल आसानी कपिलस्य गोत्रः शंकर शर्मा भारद्वाज गोत्रः गणेश हरिहरन विश्वामित्र गोत्रः प्रीतम वैधुन कृष्णा वशिष्ठ गोत्रः चावी वोहरा भारद्वाज गोत्रः ओम प्रकाश सिंह मैड राजपूत गोत्रः मनदीप सिंह अमुक गोत्रः नारायण श्रीधर घोड़के डलाब गोत्रः कुलदीप कुमार भाम्बरी पंच ब्राह्मण भोजनम। सिंघल गोत्रः, रेणु गुप्ता कश्यप गोत्रः, जोगेश जेंडे शिव गोत्रः, साई रामनाथन कश्यप गोत्रः, स्वरूप शिवा गोत्रः, पिंटू देवनाथ अमो गोत्रः, अनीता काठे कश्यप गोत्रः, राय विंसी जोसेफ पंच ब्राह्मण भोजन मौदगल्य गोत्रः, श्री हर्ष बंसल गोत्रः, मनोज कुमार झुंझुनवाला कश्यप गोत्रः, धाकर गिरी वशिष्ठ गोत्रः, जोगेश्वरी बादामी कश्यप गोत्रः, उत्तरा भाद्रपद नक्षत्र श्री संजीव कट्टरमल स्वामीन मौदगल्य गोत्रः, नलीन रैना मौदगल्य गोत्रः, अंजन कुमार दास शिवा गोत्रः, उमा देवी लोमस गोत्रः, अमित शर्मा कौचस्य गोत्रः, सुमंत महापात्र सांडिल गोत्रः, सुनीता मिश्रा कश्यप गोत्रः, देवाशीष मिश्रा श्रीवत्सला गोत्रः, सीतमसेट्टी वंशी कृष्ण नागस्य गोत्रः, संतानु कुमार मोहंती अमु गोत्रः, तुकाराम गहलोत गोत्रः, कविता बिश्नोई कश्यप गोत्रः, तान्या होप शिवा गोत्रः, टी पलानी कुमार अमु गोत्रः, अनीता काठे कश्यप गोत्रः, सुनील कुमार सिंह OF Mandavya गोत्रः, परीक्षित आब्बा शाहे महाकाल हरिवंशी गोत्रः, कविता श्रीवत्स गोत्रः, एस रविंद्र अत्रि गोत्रः, महेंद्र यादव कश्यप गोत्रः, अभिषेक गुहा कश्यप गोत्रः, राधाजी कला महर्षि गोत्रः, विजय कुमार एम कश्यप गोत्रः, अंकित श्रीवास्तव सांडिल्य गोत्रः, भास्कर भावल अमुक गोत्रः, छगन भुजबल कश्यप गोत्रः, देवाशीष मिश्रा अत्रि गोत्रः, अंशुल कुमार अंगिरस गोत्रः, सलील तंदो मंजल गोत्रः, दोड्डा थिमैया वत्स गोत्रः, मधु नागेंद्र शर्मा वाधुलस गोत्रः, शरद कुमार शिष्ट कश्यप गोत्रः, तन्मय प्रमाणिक असरी गोत्रः, ईश्वर चंद्र शर्मा कौंडिन्य गोत्रः, एस गुरुदत्त कश्यप गोत्रः, ऋषभ निगम मित्तल गोत्रः, पराग मित्तल शुक्राचार्य गोत्रः, आकाश अमृतलाल पायडीपाड़ा गोत्रः, नरेंद्र साई तेज बुब्बिल्ली आत्रेय गोत्रः, चंद्रकांत रथ कश्यप गोत्रः, सत्येंद्र राय कौंडिन्यासा कलुआसा कौंडिन्यासा गोत्रः, अरुण प्रसाद शर्मा कलुआला कौंडिन्यासा गोत्रः, कौंडिन्यासा गोत्रः, अरुण प्रसाद शर्मा कलुआला कश्यप गोत्रः, रोहित दीपक मध्यान भारद्वाज गोत्रः, अजित दिवाकर द्वि ब्राह्मण भोजन वत्स गोत्रः, मंजू सलवान कश्यप गोत्रः, लक्ष्मी नारायण मोटरिया अत्रि गोत्रः, जनक हरेंद्र सिंह कश्यप गोत्रः, मधुसूदन व्यास कश्यप गोत्रः, आकाश नेहा साहू कौंडिन्य गोत्रः, प्रकाश वैद्य गोविंदा गोत्रः, स्वरूप रानी आई पराशर गोत्रः, श्री वैभव पाटिल कश्यप गोत्रः, प्रवीण देव कृष्णन भाटिया कश्यप गोत्रः, हेमंत कुमार कश्यप गोत्रः, अभिषेक जायसवाल गरे गोत्रः, मीरा शुक्ला श्रीवस्तु पुरुष महर्षि गोत्रः, चीनुमल्ला शिवा कुमार संख्यावंश गोत्रः, एकनाथ हिरामन निगमडे मुरकुला गोत्रः, अनुषा सरबू भारद्वाज गोत्रः, संग्राम केसरी राउत राय शिवा गोत्रः, पुट्टारामा शिवा गोत्रः, कार्तिकेयन एल चेम्बुलिगेश्वर गोत्रः, ओमराम पालेम वंशी कृष्ण कौंडिन्य गोत्रः, ठाठा वेंकट कल्याण राम पैदिपाला गोत्रम, रामाकृष्ण राव कश्यप गोत्रः, आदित्य राकेश माथुर रवि गोत्रः, पद्मनाभय्या वेलुरु संताना विश्वकर्मा गोत्रः, नशः देवन आत्रेय गोत्रः, लक्ष्मी रंगनाथन कश्यप गोत्रः, कुलदीप कुमार तंदो श्रीलाकुला गोत्रः, एला मर्थी सूर्य अप्पाजी कश्यप गोत्रः, सुचिता विनय टीकम कौंडिन्य गोत्रः, वाला कृष्णन सांडिल्य गोत्रः, विश्वजित बनर्जी अमुक गोत्रः, अमिताभ सहाय कश्यप गोत्रः, हर्ष अक्कावार पराशर गोत्रः, सुनील कुमार पांडे कश्यप गोत्रः, धर्मेश पारेख कौंस गोत्रः, दत्ताराम वामन पाई शिवा गोत्रः, जनकराज एस भारद्वाज गोत्रः, Are Ganesh Bhardwaj गोत्रः, देवेश भारद्वाज मौदगल्य गोत्रः, सुनील सांडिल्य गोत्रः, पिनाकी दत्त वचाचस गोत्रः, दिलीप कुमार दास शिव गोत्रः, मीनाक्षी शुक्राचार्य गोत्रः, आशीष अमृतलाल श्रीवत्स गोत्रः, रामचंद्र गुरुमूर्ति कन्नन भारद्वाज गोत्रः, सुंदेश्वर वर्धक ब्रह्मर्षि गोत्रः, MSN Shastri Srivastava गोत्रः, चेन्नो ज्वाला अनंत स्वामी कौशल गोत्रः, रवि अरोरा कश्यप गोत्रः, रंजन उत्तम शिरोडकर चक्रपाल गोत्रम, कार्तिक कश्यप गोत्रः, याशिका कत्याल कश्यप गोत्रः, नामदेव कदम कौशिकसा गोत्रः, चुंडी चंद्रहासा जम्बू महर्षि गोत्रः, ऋत्विका एस शिव गोत्रः, रवि वीरप्पन कश्यप गोत्रः, अमृता नायर विष्णु गोत्रः, वेंकटरामनप्पा अमो गोत्रः, मीना छगन भुजबल अग्निगोत्रः, शालू शर्मा कौंडिन्य गोत्रः, अरविंद पांडुरंग नाडकर्णी गुंटुकोला गोत्रः, नागेंद्र रेड्डी अमुक गोत्रः, सारिका सिद्धार्थ सिंह भारत दवाज गठराम गोत्रः, हनुमंतराम कोट्टा मार्थी नायिथ्रिभा कश्यप गोत्रा गोत्रः, सुब्रह्मण्यन कौशिक गोत्रः, प्रद्युम्न कौशिक कश्यप गोत्रः, भरतकांति भाई मिस्त्री कौशिक गोत्रः, सुदर्शन सिंह सोलाला गोत्रः, मंडला सेन रेड्डी हिंदोयार गोत्रः, दल गोविंदा मोहंता कश्यप गोत्रः, रोहित दीपक मध्यान लोमस गोत्रः, अमित शर्मा अमुक गोत्रः, समाला रवि तेजा भारद्वाज कश्यप गोत्रः, शैलेश नरेंद्र संपद कश्यप गोत्रः, ऋषि जियांदानी कश्यप गोत्रः, राहुल मंडल वत्स गोत्रः, चारु त्यागी कौमसा गोत्रः, वेंकटेश गणपति भट्ट चंद्रकुला गोत्रः, राधा कृष्णय्या बच्चू भार्गवसा गोत्रः, मत्स्य राजू नरेन भार्गव वशिष्ठ गोत्रः, राजेश लोधिया खेमका गोत्रः, श्रीनाथ अशोक खेमका कौशिक गोत्रः, अमोल बालकृष्ण सोहोनी जेथरा गोत्रः, रामचंद्र जेठरा उपमन्यु गोत्रः, जिग्नेश भूषा कौशिक गोत्रः, अमोघ बालकृष्ण सोहोनी कश्यपसा गोत्रः, कोटामराजू भानु शेषगिरीराव कश्यप गोत्रः, रूपा चटर्जी अत्रि गोत्रः, तमाल अच्युता दास नागस्य गोत्रः, सीतिकांत अमुक गोत्रः, इंदुबेन वसनजीवासी हृतकौशिक गोत्रः, स्वप्न चक्रवर्ती वत्स गोत्रः, विकास कुमार शर्मा गहीर गोत्रः, होशियार सिंह सहरावत गोत्रः, जितेंद्र पाल सिंह कध्याप गोत्रः, मधुकर अनंत कोली भारद्वाज गोत्रः, रश्मिकांत प्रभुलाल बारोट सांडिल्य गोत्रः, धनंजय तिवारी कश्यप गोत्रः, अंजनी कुमार वर्मा गोयल गोत्रः, मरीना सिंह भारद्वाज गोत्रः, शिव कुमार कमलाकांत शेर टुकड़े कश्यप गोत्रः, दिवेश महरवानी चंद्रयान गोत्रः, प्रवीण सिंह अमो गोत्रः, सुजाता कृष्ण कुमार गौतम गोत्रः, विजय उपेंद्र कुमार ठाकर अमुक गोत्रः, बनवारी लाल वैष्णव गोत्र देवमुरारी अमुक गोत्रः, राजो कृष्णन अय्यर नरेंद्र महर्षि गोत्रः, पी प्रभुराजय्या गोयल गोत्रः, मरीना सिंह कश्यप गोत्रः, ऋषि जियांदानी उपमान्य वशिष्ठ गोत्रः, आर्थी वर्मा कश्यप गोत्रः, ऋषि जियांदानी हरितसा गोत्रः, श्रीनिवासन कश्यप गोत्रः, सतीश बाबू गुंडुपली वशिष्ठ गोत्रः, प्रमोद कुलकर्णी पशु पुनेठी गोत्रः, गौतम श्रीगिरी कौंडिन्य गोत्रम, तलायुर कृष्णमूर्ति जयरामन कौंडिन्य गोत्रः, श्रीकांत भंडारकर कौंडिन्य गोत्रः, श्रीकांत भंडारकर कश्यप गोत्रः, विनीत मुकेश भाटिया कौंडिन्य गोत्रः, विनय वासुदेव साटम भारद्वाज गोत्रः, सतीश कुमार चित्तारी कौरव गोत्रः, जय हरेंद्र व्यास चतुः ब्राह्मण भोजन वाल्मीकि गोत्रः, संतोष चंद्र कटराव मानकोष्कर पैडिपाला गोत्रः, अब्बी रेड्डी सूर्य वेंकट सत्यनारायण वरप्रसाद पैडिपाला गोत्रः, अक्की रेड्डी वरप्रसाद कश्यप गोत्रः, विप्लव प्रशांत संख्यायनस गोत्रः रवि नूतुला रामा सुब्बा राव कौंडिन्य गोत्रः गोपीचंद्र नीलकंठ महाजन कश्यप गोत्रः विक्रम विठल कोचरीकर कश्यप गोत्रः सुभी भटनागर सांडिल्य गोत्रः रामानुज बनर्जी कश्यप गोत्रः नानैया कौंडिन्य गोत्रः प्रकाश वैद्य श्रवण नक्षत्र सुधीर कुमार भारद्वाज गोत्रः मीन राशि उत्तराभाद्र नक्षत्र विजय कुमार मिश्रा कौंडिन्यसा गोत्रः रघु कुमार चिल्लर कश्यप गोत्रः प्रशांत are अमीन भारद्वाज गोत्रः रीमा महेंद्र जोशी कश्यप गोत्रः मृगेश अंबालाल पटेल सांडिल्य गोत्रः बितान चक्रवर्ती वशिष्ठ गोत्रः प्रूथा भारद्वाज गोत्रः कृष्ण कुमार सिंह कौंडिन्यसा गोत्रः ठाठा वेंकट कल्याण राम कपिल गोत्रः अरमान सिंह गोयल गोत्रः आशुतोष अरुण गुप्ता कश्यप गोत्रः सुभाष अरोड़ा वत्स गोत्रः प्रताप सिंह किशन सिंह ठाकुर कश्यप गोत्रः पारुल सक्सेना द्विब्राह्मण भोजन गौतम गोत्रः मनोहर नंजुदियाह श्रीवत्स गोत्रः पुष्य नक्षत्र we Shankar Gautam गोत्रः नील पंकज गौतम मखन मनखन महर्षि गोत्रः भुवनेश्वर मोकड्डा अमुक गोत्रः कुलभूषण प्याडे भारद्वाज गोत्रः अवनीश असवाल कश्यप गोत्रः चंद्रकांत चौधरी पुनागशिला गोत्रः एस.वी. वालाजी गरे गोत्रः संगीता देवगांवांका कश्यप गोत्रः सुभाष रामचंद्र आम्बावकर विशाखम नक्षत्र रणजीत राजेश शिवा गोत्रः जगदीश के एस पाला गोत्रः प्लाई राम बंसल गोत्रः डॉक्टर माखनलाल अग्रवाल कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः रमेश दत्त दीक्षित विपर्ला गोत्रः मूलपुरी वेंकट रंगा प्रसाद आत्रेयसा गोत्रः पुरुषोत्तम राजू सारिकोंडा कश्यप गोत्रः उर्मिला हद्दा भाई बारिया मघम नक्षत्रम शीला संजीव शिवा गोत्रः बालाजी पिल्लई श्रीवत्स गोत्रः अश्विन अय्यर गौतम गोत्रः अजय कुमार दुबे नागेश्वर गोत्रः रामाकृष्ण पटनायक धनंजय गोत्रः चेतन सामंत भारद्वाज गोत्रः राजेंद्र कुमार जोशी वशिष्ठ गोत्रः नरसिंह राव बदेरदिन्नी मुई गुईदाइया गोथराम गोत्रः अरुण कुमार दुरई राजन कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः चारु त्यागी कैम गोत्रः गोपाल कैम खेमका गोत्रः श्रीनाथ खेमका माणक भंडारी गोत्रः करुण नाइट्रावा कश्यप गोत्रः गणपति शंकरण अग्नि गोत्रः शालू शर्मा भारद्वाज गोत्रः बाला रामा बाला सुब्रमण्यन कश्यप गोत्रः रश्मि उमाशंकर तिवारी कौशिक गोत्रः शेखर तलवलकर कश्यप गोत्रः कपिल सजनानी कौशिक गोत्रः रंजन पटनायक कश्यप गोत्रः राकेश एल भारद्वाज गोत्रः जोगेश अरविंद पुराणिक पांडुऋषि गोत्रः संतोष गंगोने अत्रि गोत्रः अमित राणा कश्यप गोत्रः जिग्ना रोहित पंचाल चेनोला गोत्रम सूर्यप्रकाश चेरुकुपल्ली जमदग्नि गोत्रः विश्वास दत्तात्रय मूले कश्यप गोत्रः गोपीनाथ एच कश्यप गोत्रः राजेंद्र प्रसाद सौ जातुकर्ण गोत्रः रमेश चंद्र पंडा सालिसाना गोत्रः शीतल काम्बले पंचब्राह्मण भोजन ढचोलिया गोत्रः उदित मलसरिया भारद्वायसा गोत्रः बोगिराला अनिल कुमार अमुक गोत्रः परज विद्यार्थी द्विब्राह्मण भोजन कश्यप गोत्रः रामचंद्र के नागुला गोत्रः सिरापू प्रदीप रेड्डी कौंडिन्य गोत्रः वांगा मोहन गौड़ सांडिल गोत्रः कुणाल अंतानी कश्यप गोत्रः बाघवान दास मलकानी कश्यप गोत्रः शांतनु श्रीवास्तव भ्रातद्वाज गोत्रः धनंजय त्र्यंबक निघोजकर। पैदीपाला गोत्रः, सूर्यनारायण एलिसेटला गोत्रः, आनंद केदारनाथ बच्चस गोत्रः, सौदामनी दास बुधनाकुला गोत्रः, MP Nagaiah Shetty बच्चस गोत्रः, शुभदा दास गहिर गोत्रः, होशियार सिंह गहिर गोत्रः, होशियार सिंह जमदग्नि गोत्रः, चंद्रहास हरिनायक कौशिका गोत्रः, राजेश्वरी राय कुरुनीला गोत्रः, सत्यनारायण सावर्ण गोत्रः, मनीषा तिवारी अमु गोत्रः, शिल्पा के we कन्माकुला गोत्रः, चीलिमेला राजेश्वर रेड्डी सांडिल गोत्रः, कृष्णेदु प्रधान कौंडिन्यासा गोत्रः, देसाई भास्कर राव अमु गोत्रः, मुसुनूरी वेंकटेश्वर राव वशिष्ठ गोत्रः, प्रशांत सथाये कौंडिन्य गोत्रः, किरण बत्तुल्ला पुप्पल्ला गोत्रः, टी राजा राम मोहन राय अमु गोत्रः, आशीष कुमार बकाया कश्यप गोत्रः, श्री हंसराज नागस्य गोत्रः, सतव्रत साहू अमु गोत्रः, शेफाली समदरिया कश्यप गोत्रः, अनुरूप नाथ अथरेया गोत्रः, मोहन शंकर नारायणन श्रीवत्स गोत्रः, तिरुमल्लाई नल्लान चक्रवर्ती रंगराजन द्विब्राह्मण भोजन सवर्ण गोत्रः, अनुराग पांडे कौशिक गोत्रः, प्रसाद पाठक कश्यप गोत्रः, जगन्नाथ बनकर गोयल गोत्रः, आशुतोष अरुण गुप्ता देवल आचार्य गोत्रः, वरुण राजे देवल आचार्य गोत्रः, वरुण राजे विष्णु गोत्रः, विश्वनाथ हेगड़े बुमन्नु गोत्रः, सुचक जानी अथयशा गोत्रः, शशांक सेठी खत्री गोत्रः, अनिलजीत सिंह सेठी सांडिल गोत्रः, अनिर्वाण बनर्जी गुज्जल गोत्रः, कप्पल वेंकटेश्वरलु सांडिल गोत्रः, अनिर्वाण बनर्जी सांडिल गोत्रः, अनिर्वाण बनर्जी सांडिल गोत्रः, अजित बनर्जी कौशल गोत्रः, गौरव मेहरोत्रा कौंडिन्य गोत्रः, पुंडलिक सुब्बराय पाई कौंडिन्य गोत्रः, पुंडलिक सुब्बराय पाई सांडिल गोत्रः, नारायण मुकुंद कोलंबकर जामवंत गोत्रः, रणजीत बालकृष्ण खानविलकर अमु गोत्रः, प्रकाश बराज भारद्वाज गोत्रः, पद्मिनी रविंद्रनाथ कश्यप गोत्रः, उत्तर भद्रपद नक्षत्र श्री संजीव कट्टरमल अमु गोत्रः, पूनम वडेरा कौशल गोत्रः, अनिरुद्ध पंच ब्राह्मण भोजन अमु गोत्रः, भारत वेद वीरागदन्ना अलिमान गोत्रः, विश्वजित पाल अमु गोत्रः, थियागराजन आर्य कौशिक गोत्रः, हरश्चल एंड पूर्वी त्रिवेदी एरुवाकला गोत्रः, चंद्र वेंकट कृष्ण अलिम्मन गोत्रः, राजो कुंडू अमु गोत्रः, राघवेंद्र राव उम्मल नेनी कश्यप गोत्रः, दीनू एंटोनी वीरला गोत्रः, आवाला पांडु रंगाराव भारद्वाज गोत्रः, श्रीनिवास राव गन्नम राजू गौतम गोत्रः, सूरज्या नारायण मिश्रा भारद्वाज गोत्रः, जितेंद्र नाथ चतुर्वेदी कश्यप गोत्रः, अशोक पाटिल कश्यप गोत्रः, देवन रियान जोसेफ कश्यप गोत्रः, संदीप हरि मासये कुत्स गोत्रः, प्रसाद नाइक हरितस्य गोत्रः, विनायक श्रीनिवास सुपेकर धन्वंतरी गोत्रः, सौम्यदर्शी सेन गुप्ता चंद्रात्रेय गोत्रः, प्रकाश कुमार भारद्वाज गोत्रः, योगेश कुमार व्यास कश्यप गोत्रः, टू बी आज काक मर्जिक टूब एस कैच मार चिक कछवाह गोत्रः, अंजलि श्रृंगौ गोत्रः, पंकज नामदेव नेमाड़े भूत उपमन्यु गोत्रः, विद्यापति भूषण भारद्वाज गोत्रः, संदीप हरीश कुमार शर्मा भारद्वाज गोत्रः, संदीप हरीश कुमार शर्मा कश्यप गोत्रः, जाया महतानी भारद्वाज गोत्रः, मयूर श्रीधर सर्कस गोत्रः, मधुकर उपमान्य वशिष्ठ गोत्रः, अर्थी वर्मा कश्यप गोत्रः, ऋषि जियंदानी हरित्सा गोत्रः, श्रीनिवासन कश्यप गोत्रः, सतीश बाबू गुंडुपल्ली वशिष्ठ गोत्रः, प्रमोद कुलकर्णी पशुपुनेठी गोत्रः, गौतम श्रीगिरी कौंडिन्य गोत्रम। तलायुर कृष्णमूर्ति जयरामन कौंडिन्य गोत्रः श्रीकांत भंडारकर कौंडिन्य गोत्रः श्रीकांत भंडारकर कश्यप गोत्रः विनीत मुकेश भाटिया कौंडिन्य गोत्रः विनय वासुदेव साटम भारद्वाज गोत्रः सतीश कुमार चित्तारी कौरव गोत्रः जय हरेंद्र व्यास चतुः ब्राह्मण भोजन वाल्मीकि गोत्रः संतोष चंद्र कट्टाराव मानकुष्कर पैदीपाला गोत्रः अब्बी रेड्डी सूर्य वेंकट सत्यनारायण वरप्रसाद पैडीपाला गोत्रः अक्की रेड्डी वरप्रसाद कश्यप गोत्रः विप्लव प्रशांत सांख्यानस गोत्रः रवि नूतुला रामा सुब्बाराव कौंडिल्य गोत्रः गोपीचंद्र नीलकंठ महाजन कश्यप गोत्रः विक्रम विठल कोचरेकर कश्यप गोत्रः सुबी भटनागर सांडिल्य गोत्रः रामानुज बनर्जी कश्यप गोत्रः नानय्या कौंडिन्य गोत्रः प्रकाश वैद्य श्रवण नक्षत्र सुधीर कुमार भारद्वाज गोत्र मीन राशि उत्तरा भाद्रपद नक्षत्र विजय कुमार मिश्रा कौंडिन्यसा गोत्रः रघु कुमार चिल्लर कश्यप गोत्रः प्रशांत are अमीन भारद्वाज गोत्रः रीमा महेंद्र जोशी कश्यप गोत्रः मृगेश अंबालाल पटेल सांडिल्य गोत्रः वितान चक्रवर्ती वशिष्ठ गोत्रः प्रूथा भारद्वाज गोत्रः कृष्ण कुमार सिंह कौंडिन्यस्या गोत्रः ठाठा वेंकट कल्याण रामा कपिल गोत्रः अरमान सिंह गोयल गोत्रः आशुतोष कुमार गुप्ता कश्यप गोत्रः सुभाष अरोड़ा वत्स गोत्रः प्रताप सिंह किशन सिंह ठाकुर कश्यप गोत्रः पारुल सक्सेना द्विब्राह्मण भोजन गौतम गोत्रः मनोहर नंजुदिया श्रीवत्स गोत्रः पुष्य नक्षत्र बी शंकर गौतम गोत्रः नील पंकज गौतम मनखन महर्षि गोत्रः भुवनेश्वर मुकड्डा अमुक गोत्रः कुलभूषण पयाडे भारद्वाज गोत्रः अवनीश असवाल कश्यप गोत्रः चंद्रकांत चौधरी पूना गसीला गोत्रः एस.वी. बालाजी गरे गोत्रः संगीता देव गावांका कश्यप गोत्रः सुहास रामचंद्र आम बावकर विशाकम नक्षत्रम रणजीत राजेश शिवा गोत्रः जगदीश के.एस. पाला गोत्रः प्यासई राम वंसल गोत्रः डॉक्टर माखनलाल अग्रवाल कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः रमेश दत्त दीक्षित विपर्ला गोत्रः मूलपुरी वेंकट रंगा प्रसाद आत्रेयसा गोत्रः पुरुषोत्तम राजू सारिकोंडा कश्यप गोत्रः उर्मिला हदा भाई वारिया मघम नक्षत्रम शीला संजीव शिवा गोत्रः बालाजी पिल्लई श्रीवत्स गोत्रः अश्विन अय्यर गौतम गोत्रः अजय कुमार दुबे नागेश्वर गोत्रः रामाकृष्ण पटनायक धनंजय गोत्रः चेतन सामंत भारद्वाज गोत्रः राजेंद्र कुमार जोशी वशिष्ठ गोत्रः नरसिंह राव बदेर दिन्नी मुरुंग गुदैया गोथराम गोत्रः अरुण कुमार दूरई राजन कश्यप गोत्रः समृद्धि दुबे वत्स गोत्रः चारु त्यागी कैम गोत्रः गोपाल कैम खेमका गोत्रः श्रीनाथ खेमका माणक भंडारी गोत्रः करुण नाइट्राबा कश्यप गोत्रः गणपति संकरण अग्नि गोत्रः शालू शर्मा भारद्वाजा गोत्रः रामा बाला सुब्रमण्यन कश्यप गोत्रः रश्मि उमाशंकर तिवारी कौशिक गोत्रः शेखर तलवलकर कश्यप गोत्रः कपिल सजनानी कौशिक गोत्रः रंजन पटनायक कश्यप गोत्रः राकेश एल भारद्वाज गोत्रः योगेश अरविंद पुराणिक पांडु ऋषि गोत्रः संतोष गंगोने अत्रि गोत्रः अमित राणा कश्यप गोत्रः जिग्ना रोहित पांचाल चेनोला गोत्रम सूर्यप्रकाश शेरुकुप्पल्ली जमदग्नि गोत्रः विश्वास दत्तात्रेय मूले कश्यप गोत्रः गोपीनाथ एच। कश्यप गोत्र, राजेंद्र प्रसाद सौ जातुकर्ण गोत्र, रमेश चंद्र पंडा सालिसाना गोत्र, शीतल काम्बले पंच ब्राह्मण भोजन ढचोलिया गोत्र, उदित मलसरिया भारद्वाजसा गोत्र, ओ गिराला अनिल कुमार अमुक गोत्र, परज विद्यार्थी द्वि ब्राह्मण भोजन कश्यप गोत्र, रामचंद्र के नागुला गोत्र, सिरापू प्रदीप रेड्डी कौंडिन्य गोत्र, वांगा मोहन गौड़ सांडिल्य गोत्र, कुणाल अंतानी कश्यप गोत्र, वान दास मलकानी कश्यप गोत्र, शांतनु श्रीवास्तव भ्रातद्वाज गोत्र, धनंजय त्र्यंबक निघोजकर पैदीपाला गोत्र, सूर्य नारायण एरिसेटला गोत्र, आनंद केदारनाथ वचस गोत्र, सौदामनी दास बुधनाकुला गोत्र, MP Nagaiah Shetty बच्चस गोत्र, शुभदा दास गहिर गोत्र, होशियार सिंह गहिर गोत्र, होशियार सिंह जमदग्नि गोत्र, चंद्रहास हरि नाइक कौशिका गोत्र, राजेश्वरी राय कुरुनिल्ला गोत्र, सत्यनारायण सावण गोत्र, मनीषा तिवारी अमुक गोत्र, शिल्पा केवी कन्माकुला गोत्र, चीलिमेला राजेश्वर रेड्डी सांडिल गोत्र, कृष्णेन्दु प्रधान कौंडिन्यसा गोत्र, देसाई भास्कर राव अमुक गोत्र, मुसुनूरी वेंकटेश्वर राव वशिष्ठ गोत्र, प्रशांत सथाये कौंडिन्य गोत्र, किरण वत्तुला पुप्पला गोत्र, टी राजाराम मोहन राय अमुक गोत्र, आशीष कुमार बकाया कश्यप गोत्र, श्री हंसराज नागस्य गोत्र, सतव्रत साहू अमुक गोत्र, शेफाली समदरिया कश्यप गोत्र, अनुरूपनाथ अथया गोत्र, मोहन शंकर नारायणन श्रीवत्स गोत्र, तिरुमलाई नल्लान चक्रवर्ती रंगराजन द्विब्राह्मण भोजन सवर्ण गोत्र, अनुराग पांडे कौशिक गोत्र, प्रसाद पाठक कश्यप गोत्र, जगन्नाथ बनकर गोयल गोत्र, आशुतोष अरुण गुप्ता देवल आचार्य गोत्र, वरुण राजे देवल आचार्य गोत्र, वरुण राजे विष्णु गोत्र, विश्वनाथ हेगड़े उपमन्यु गोत्र, सूचक जानी अथयसा गोत्र, शशांक सेठी खत्री गोत्र, अनिलजीत सिंह सेठी सांडिल गोत्र, अनिर्वाण बनर्जी गुज्जल गोत्र, कप्पल वेंकटेश्वरलु सांडिल गोत्र, अनिर्वाण बनर्जी सांडिल गोत्र, अनिर्वाण बनर्जी सांडिल गोत्र, अजित बनर्जी कौशल गोत्र, गौरव मेहरोत्रा कौंडिन्य गोत्र, पुंडलिक सुब्बराय पाई कौंडिन्य गोत्र, पुंडलिक सुब्बराय पाई सांडिल गोत्र, नारायण मुकुंद कोलंबकर जामवंत गोत्र, रणजीत बालकृष्ण खनविलकर अमुक गोत्र, प्रकाश बराज भारद्वाज गोत्र, पद्मिनी रविंद्रनाथ कश्यप गोत्र, उत्तर भद्रपद नक्षत्र श्री संजीव कट्टरमल अमुक गोत्र, पूनम बडेरा कौशल गोत्र, अनिरुद्ध पंच ब्राह्मण भोजन अमुक गोत्र, भारत वीरागदन्ना अलिमान गोत्र, विश्वजीत पाल अमुक गोत्र, थियागराजन are Kaushik गोत्र, हरश्चल एंड पूर्वी त्रिवेदी एरुवा कला गोत्र, चंद्रु वेंकट कृष्ण अलिमन गोत्र, राजू कुंडू अमुक गोत्र, राघवेंद्र राव उम्मलनेनी कश्यप गोत्र, दीनू एंटोनी बिरला गोत्र, अवाला पांडु रंगाराव भारद्वाज गोत्र, श्रीनिवास राव गन्मराजू गौतम गोत्र, सूरज्या नारायण मिश्रा अमुक गोत्र, उड़ाई प्रसाद सिंह अमुक गोत्र, राधा कृष्ण खरू कश्यप गोत्र, अय्यप्पन नायर कश्यप गोत्र, विजय भाई रावजी भाई खाचरिया भारद्वाज गोत्र, गिरीश बोरा पोगुनूरु गोत्र, पी रामकृष्ण शिव गोत्र, पद्म एस अमृत फ्रैंक शिवा गोत्र, पिंटू देवनाथ जेठरा गोत्र, रमेश चंद्र जेठरा कौशिक गोत्र, गौरव कपूर पशुनासी गोत्र, गंगा बाबू डेडिव कश्यप गोत्र, अभिषेक शर्मा अत्रे गोत्र, रवि करले, कश्यप गोत्र, शतविषा नक्षत्र, थिया डिसूजा, फिलिप जोसेफ, कश्यप गोत्र, ऋषि जियन दानी, शिव गोत्र, शरद चंद्र एन, कश्यप गोत्र, गैब्रियला पैडिपाला गोत्र, कोटारी साई संतोष, कश्यप गोत्र, प्रदीप पावले, कश्यप गोत्र, तान्या होप, कश्यप गोत्र, नलिनी दिगंबर होनराव, अमु गोत्र, दिगंबर मारुति होनराव, कटियार गोत्र, विनीता कुमारी, अमुक गोत्र, नवीन गैब्रियल, कौशिक गोत्र, रंजन पटनायक, सूर्य नारायण गर्ग गोत्र, प्रभु दयाल रुंगटा, शिवा गोत्र, कार्तिकेयन एल, कश्यप गोत्र, तेजस परिमल मेहता, अमुक गोत्र, जसवंत लाल छगन लाल मेहता, गौतम गोत्र, कौशिक बोस, खतीस चमद्रा दत्ता, शिव गोत्र, मीनाक्षी, कश्यप गोत्र, मनजीत सिंह, मौदगोल्या गोत्र, संजय दास गुप्ता, कश्यप गोत्र, रोहित दीपक मध्यान, कश्यप गोत्र, संजय कुमार सिंह, कोनपाला गोत्र, राजदी राम रेड्डी, राजदी वेंकटराम नरसिम्हा रेड्डी। एतेषां यजमानानां सर्वविध कल्याणार्थम अद्य काशीस्थ बटुक वैदिक ब्राह्मणानां नाना पक्वानेन भोजयिष्ये। ओम नमो ब्रह्मण्य देवाय गोब्राह्मण हिताय च जगद्धिताय कृष्णाय गोविंदाय नमो नमः। अभी आप लोगों ने देवधाम के माध्यम से यहाँ पर जो ब्राह्मण भोजन कराया है, आप लोग बहुत ही भाग्यशाली हैं कि देवधाम के माध्यम से जुटे हैं और देवधाम के माध्यम से ऐसे ऐसे शुभ कर्म आप लोगों के द्वारा हो रहा है। ऐसे ही देवधाम से जुटे रहें और ब्राह्मण भोजन, गौ सेवा, दीपदान इत्यादि अर्पण, सभी देवताओं के जो अलग अलग अर्पण की सामग्री है अर्पण करें, पितरों के लिए अर्पण करें। देवधाम से जुटे रहें और अपना कल्याण करते रहें। ओम नमः शिवाय।